नवदुर्गा स्तुतिः शैलपुत्री स्तुतिः ध्यानं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यस्नेहमुखीं क्षीणमध्यां नितम्बनीम् अथ स्तोत्रम् प्रथम दुर्गा त्वं हि भवसागरतारिणी धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिप्रदायिनी शैलपुत्री प्रणमाम्यहम् अथ कवचम् ओंकारः मे शिरः पातु मूलाधार निवासिनी ह्रींकारः पातु ललाटे बीजरूपा महेश्वरी श्रीकारः पातु वदने लज्जारूपा महेश्वरी हूंकारः पातु हृदये तारिणी शक्तिः स्वधृता फट्कारः पातु सर्वांगे सर्वसिद्धिफलप्रदा ज्ञानं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यस्नेहमुखीं क्षीणमध्यां नितम्बनीम् अथ स्तोत्रम् प्रथम दुर्गा त्वं हि भवसागरतारिणी धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिप्रदायिनी शैलपुत्री प्रणमाम्यहम् अथ कवचम् ओंकारः मे शिरः पातु मूलाधार निवासिनी ह्रींकारः पातु ललाटे बीजरूपा महेश्वरी श्रीकारः पातु वदने लज्जारूपा महेश्वरी हूंकारः पातु हृदये तारिणी शक्तिः स्वधृता फट्कारः पातु सर्वांगे सर्वसिद्धिफलप्रदा ज्ञानं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यस्नेहमुखीं क्षीणमध्यां नितम्बनीम् अथ स्तोत्रम् प्रथम दुर्गा त्वं हि भवसागरतारिणी धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिप्रदायिनी शैलपुत्री प्रणमाम्यहम् अथ कवचम् ओंकारः मे शिरः पातु मूलाधार निवासिनी ह्रींकारः पातु ललाटे बीजरूपा महेश्वरी श्रीकारः पातु वदने लज्जारूपा महेश्वरी हूंकारः पातु हृदये तारिणी शक्तिः स्वधृता फट्कारः पातु सर्वांगे सर्वसिद्धिफलप्रदा ज्ञानं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां
वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यस्नेहमुखीं क्षीणमध्यां नितम्बनीम्। अथ स्तोत्रम्। प्रथम दुर्गा त्वं हि भवसागरतारिणी धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिप्रदायिनी शैलपुत्री प्रणमाम्यहम्। अथ कवचम्। ओंकारः मे शिरः पातु मूलाधार निवासिनी ह्रींकारः पातु ललाटे बीजरूपा महेश्वरी श्रीकारः पातु वदने लज्जारूपा महेश्वरी हूंकारः पातु हृदये तारिणी शक्तिः स्वधृता फट्कारः पातु सर्वांगे सर्वसिद्धिफलप्रदा। ज्ञानम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यस्नेहमुखीं क्षीणमध्यां नितम्बनीम्। अथ स्तोत्रम्। प्रथम दुर्गा त्वं हि भवसागरतारिणी धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिप्रदायिनी शैलपुत्री प्रणमाम्यहम्। अथ कवचम्। ओंकारः मे शिरः पातु मूलाधार निवासिनी ह्रींकारः पातु ललाटे बीजरूपा महेश्वरी श्रीकारः पातु वदने लज्जारूपा महेश्वरी हूंकारः पातु हृदये तारिणी शक्तिः स्वधृता फट्कारः पातु सर्वांगे सर्वसिद्धिफलप्रदा। ज्ञानम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यस्नेहमुखीं क्षीणमध्यां नितम्बनीम्। अथ स्तोत्रम्। प्रथम दुर्गा त्वं हि भवसागरतारिणी धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिप्रदायिनी शैलपुत्री प्रणमाम्यहम्। अथ कवचम्। ओंकारः मे शिरः पातु मूलाधार निवासिनी ह्रींकारः पातु ललाटे बीजरूपा महेश्वरी श्रीकारः पातु वदने लज्जारूपा महेश्वरी हूंकारः पातु हृदये तारिणी शक्तिः स्वधृता फट्कारः पातु सर्वांगे सर्वसिद्धिफलप्रदा। ज्ञानम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां
पटांबर परिधानाम रत्नकिरीटां नानालंकारभूषिताम् प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुंगकुचां कमनीयां लावण्यस्नेहमुखीं क्षीणमध्यां नितम्बनीम्। अथ स्तोत्रम्। प्रथम दुर्गा त्वं हि भवसागरतारिणी धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानंद प्रदायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोह विनाशिनी भुक्ति मुक्ति प्रदायिनी शैलपुत्री प्रणमाम्यहम्। अथ कवचम्। ओंकारः मे शिरः पातु मूलाधार निवासिनी ह्रींकारः पातु ललाटे बीजरूपा महेश्वरी श्रीकारः पातु वदने लज्जारूपा महेश्वरी हूंकारः पातु हृदये तारिणी शक्तिः स्वधृता फट्कारः पातु सर्वांगे सर्वसिद्धिफलप्रदा। ज्ञानम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटांबरपरिधानां रत्नकिरीटां नानालंकारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुंगकुचां कमनीयां लावण्यस्नेहमुखीं क्षीणमध्यां नितम्बनीम्। अथ स्तोत्रम्। प्रथम दुर्गा त्वं हि भवसागरतारिणी धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानंद प्रदायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोह विनाशिनी भुक्ति मुक्ति प्रदायिनी शैलपुत्री प्रणमाम्यहम्। अथ कवचम्। ओंकारः मे शिरः पातु मूलाधार निवासिनी ह्रींकारः पातु ललाटे बीजरूपा महेश्वरी श्रीकारः पातु वदने लज्जारूपा महेश्वरी हूंकारः पातु हृदये तारिणी शक्तिः स्वधृता फट्कारः पातु सर्वांगे सर्वसिद्धिफलप्रदा। ज्ञानम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटांबरपरिधानां रत्नकिरीटां नानालंकारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुंगकुचां कमनीयां लावण्यस्नेहमुखीं क्षीणमध्यां नितम्बनीम्। अथ स्तोत्रम्। प्रथम दुर्गा त्वं हि भवसागरतारिणी धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानंद प्रदायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोह विनाशिनी भुक्ति मुक्ति प्रदायिनी शैलपुत्री प्रणमाम्यहम्। अथ कवचम्। ओंकारः मे शिरः पातु मूलाधार निवासिनी ह्रींकारः पातु ललाटे बीजरूपा महेश्वरी श्रीकारः पातु वदने लज्जारूपा महेश्वरी हूंकारः पातु हृदये तारिणी शक्तिः स्वधृता फट्कारः पातु सर्वांगे सर्वसिद्धिफलप्रदा। ज्ञानम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटांबरपरिधानां रत्नकिरीटां नानालंकारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुंगकुचां
कमनीयां लावण्यस्नेहमुखीं क्षीणमध्यां नितम्बनीम्। अथ स्तोत्रम्। प्रथम दुर्गा त्वं हि भवसागरतारिणी धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिप्रदायिनी शैलपुत्री प्रणमाम्यहम्। अथ कवचम्। ओंकारः मे शिरः पातु मूलाधार निवासिनी ह्रींकारः पातु ललाटे बीजरूपा महेश्वरी। श्रीकारः पातु वदने लज्जारूपा महेश्वरी। हूंकारः पातु हृदये तारिणी शक्तिः स्वधृता। फट्कारः पातु सर्वांगे सर्वसिद्धिफलप्रदा। ज्ञानम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां। प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यस्नेहमुखीं क्षीणमध्यां नितम्बनीम्। अथ स्तोत्रम्। प्रथम दुर्गा त्वं हि भवसागरतारिणी धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिप्रदायिनी शैलपुत्री प्रणमाम्यहम्। अथ कवचम्। ओंकारः मे शिरः पातु मूलाधार निवासिनी ह्रींकारः पातु ललाटे बीजरूपा महेश्वरी। श्रीकारः पातु वदने लज्जारूपा महेश्वरी। हूंकारः पातु हृदये तारिणी शक्तिः स्वधृता। फट्कारः पातु सर्वांगे सर्वसिद्धिफलप्रदा।